क्षमोक्षधारिणीं नित्यस्तावत्महस्तानामभवद्वग्रहे सर्वमङ्गलयुक्तां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दाते भूतदमस्तवनिदानं भवानि कुङ्कुमनीलु दाते भूतदमस्तवनिदां लोकेकवनिदाकरं श्रीमन्मन्दकटाक्षलप्येतिके प्रावद्भूतास्मिन् कीर्तिवृजमृददातमे शुक्तिवातमालेत ज्येष्ठादिन्द्राश्च लक्ष्मीं गन्धद्धारां नित्यविश्चाङ्गरिशिनीं रामे भक्त्वेत्रिहं मनसा काममागो पचवानागं रूपाणां मन्यतां त्रियतां याता कर्तवानां प्रजाभूतमायी कर्तवां श्रियं वातले मे कुले मातरम् आपत्प्रदयन्ते जक्लेतां रुचया तत्रः पुत्रः सर्वं श्रीदेवी प्रोक्तं पद्मासने पद्मने पद्मप्रे पद्मने पद्मास्ते पद्मचराताख्यते विश्वप्रे विष्णुमनाकरणे मल्पशुगावस्थानाभरणं लक्ष्मी जितेन्द्रमोक्षलब्धा मणिकनिकनिकचितां हेमकुम्भे नित्यस्तावत्तहस्तानां भववस्तवचक्रहे सर्वमङ्गलयुक्तां लक्ष्मीं क्षीरसमुद्रराजतनयां ॐ विष्णुवत्ते च विद्महे लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी दाते भूतनमस्तदेववनिधां लोकेकदीपाकरं त्रयमन्मन्दकटाक्षलब्धौर्वेन्द्रा गङ्गाधरां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बका देवी नारायणमस्तके लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दाते भूतनमस्तदेववनिधां कांसोत्पदं वरण्यपराकारमन्त्रं चरयन्ते दृक्पादर्पयन्ति धाम पद्मात्रदे पद्मवर्णेत्रामे भक्वेत्र्यहम् ॐ ऐं ह्रीं श्रीं सर्वकारिण्ये नमः ॐ ऐं ह्रीं श्रीं पुष्परूढाय नमः ॐ ऐं ह्रीं श्रीं ॐ गरुडरोहिण्ये नमः ॐ ऐं ह्रीं श्रीं शुभाय नमः ॐ ऐं ह्रीं श्रीं चक्षुक्षण्ये नमः ॐ ऐं ह्रीं श्रीं क्लीं क्लीं श्रीपादे नमः ॐ ऐं ह्रीं श्रीं शुद्धाय नमः ॐ
స్వామి అమ్మ ఎదురే అఖిలాండ కోటి బ్రహ్మాండ నాయకరంత కోటి శక్తి సంపూర్ణ మహాదేవి మహాకాళి